उत्साहेन अनुष्ठित कृतवन्तः। रिपब्लिकन प्रत्याशी डोनाल्ड ट्रम्प अमेरिकादेशस्य 45तमः नूतनः राष्ट्राध्यक्षः चिताः। पाकिस्तानस्य बलूचिस्तान प्रान्ते आइसिस इति उग्रवादिभिः गतदिवसे दुरापादिते भीषणविस्फोटके 52 जनाः मृताः, शताधिकाश्च क्षताः सूच्यन्ते। टाटा इति उद्योगसंस्थायाः निदेशकमण्डलः एकेन आकस्मिकनिर्णयेन अध्यक्षं साइरस मिस्त्री निराकृतवान्। राजकोटे भारत-इंग्लैण्डयोः मध्ये अनुवर्तमानः प्रथमः क्रिकेट् निकषद्वन्द्वः अनिर्णयात्मकम् अवसानं प्रति अग्रेसरः अभवत्। सायना नेहवाल आगामी मासे चाइना ओपन इत्यस्मिन् द्वन्द्वे परितिष्ठति। 50 मूल्ययुतानि धनपत्राणि व्यवहारेभ्यः स्थगितानि। आप्तराष्ट्रस्थानं प्रत्यावर्तनं दशरात्रा उत्सवः सम्पन्नः। भारतदेशस्य वातावरणं मालिनं। रीटा बहुगुण वाजपेयीं गता। संस्कृत संभाषणाभियानम् अथवा रामायण वाचन व्याख्या कार्यक्रमः। वार्ताः विस्ताररूपेण। प्रधानमंत्री नरेंद्र मोदी नवंबर 8 दिनांकात् सायंकालतः समग्रे भारतदेशे 50 मूल्ययुतानि धनपत्राणि दैनाधिक सर्वार्थिक व्यवहारेभ्यः स्थगितानि केन्द्रप्रशासनेन इति नवदेहल्यां दूरदर्शनादि माध्यमद्वारा जनानुवाच। कतिपयदिवसेष्वेव नूतनानि 500 धनपत्राणि 2000 धनपत्राणि केन्द्रद्वारैव मुद्रापयिष्यन्ति। नवंबर 10 दिनांकात् डिसेंबर अंतदिनांकात् यावत् जनाः स्वसमीपे स्थितानि 50 धनपत्राणि 1000 मूल्य धनपत्राणि वित्तकोषागारात् गत्वा कोषागारादिभ्यः दत्वा विनिमयरूपेण 100 पत्राणि स्वीकर्तुम् अवकाशाः वर्तन्ते। आधारपत्र मतदानपरिचयपत्रम् आयोग्य संख्यापत्रं पैन कार्ड वा दत्वा धनानि प्रत्यवर्तयितुम् अवकाशाः सन्ति। धनिकाः बहवः अक्रममार्गे भूरिधनानि सम्पादयित्वा कोषागारेषु रहसि निक्षिप्यवन्तः। तेषाम् अक्रममार्गे सम्पादितानि धनानि हठात् गृहीतुम् अपि केन्द्रं प्रशासनेन कठिनक्रमाः स्वीकृताः। नवंबर 10, 11, 12 दिवसेषु औषधापणेषु सर्वकारीय दुग्ध वितरण केन्द्रेषु केन्द्र सर्वकार राज्य सर्वकार स्वाम्य सहकारापणेषु पेट्रोल तैल संचित घटक स्थानेषु सर्वकारीय बस्यान रेलयान विमानयान केन्द्रेषु 50 मूल्य रूप्यकं धनपत्राणि स्वीकर्तुम् आदेशः केन्द्र सर्वकारेण समादिष्टः। अक्टूबर मासे भारते विदेशेषु च स्थिताः भारतीयाः दीपावल्याः पर्वम् अति उत्साहेन अनुष्ठितवन्तः। समस्ते भारते जनाः स्वीगृहान् दीपैः सुसज्जितवान् स्फोटकान् अस्फोटयन् ईश्वरं नमस्कृत्य अपि च उत्सवस्य स्वादिष्टं भोजनम् अमोदयन्। सिङ्गापुर देशे लिटिल इंडिया इत्यस्मिन् स्थले सुन्दराः विद्युद्दीपाः सरङ्गूर्मार्गं प्रकाशितवन्तः। अपि च नॉर्थ ईस्ट लाइन इत्यस्य रेलयानानि रङ्गवल्लीभिः सुसज्जितानि आसन्। दशरात्रा उत्सवः भारतदेशे सम्पन्नः। समग्रे देशे दशरात्रोत्सवः सम्पन्नः। विजयदशम्यां मैसूरुनगरे गजयात्रोत्सवः महता वैभवेन प्रचलति।
लक्षो जनाः देशस्य नानाभागेभ्यः आयता अद्भुतम् उत्सवं दृष्ट्वा आनन्दतुन्दिलाः सम्भवन्। विजयदशमी दिवसे राष्ट्रस्य राजधान्यां नवदिल्ल्यां रामलीला सम्पन्ना। रावणसंहारस्य दिनमिदम् इति तत्र रामलक्ष्मणवेषधारिणौ युवानौ नाणप्रयोगं कृत्वा सङ्केतिकया रावणसंहारम् अकुरुताम्। अस्मिन् उत्सवसमारम्भे प्रधानमन्त्री श्रीमान् नरेन्द्र मोदिः भागम् अवहत्। डोनाल्ड ट्रम्प अमेरिका देशस्य 45तमः राष्ट्रपतिः चितोऽस्ति। राष्ट्रपतिपदस्य निर्वाचने डेमोक्राट् प्रत्याशी हिलरी क्लिंटन ट्रम्प वर्येण पराजिता। डेमोक्राट् प्रत्याशी हिलरी क्लिंटन वर्यया ट्रम्प वर्यं दूरभाषतः निजपराजयं स्वीकृतम्। अनया विजया समं डेमोक्राट् दलस्य अष्टवर्षात्मक शासनं समाप्तिं गतम्। रियल एस्टेट डेवलपर एवं रियालिटी टीवी इत्यस्य पूर्वसञ्चालकः ट्रम्प वर्यः 270 निर्वाचकमतानि अधिगतानि। तस्य चतुर्वर्षात्मकः कार्यकालः आगामि वर्षस्य जनवरी मासस्य 20 तारिकातः प्रारप्स्यते। विजयम् अधिगत्य स्वीय विजयभाषणे श्री ट्रम्प वर्येण प्रोक्तं यत् अमेरिका देशः सर्वैः देशैः सह मिलित्वा कार्यम् आचरिष्यति। पाकिस्तानस्य बलूचिस्तान प्रान्ततटे सुदूरवर्तिनि सूफी मुस्लिम समाजौ उग्रवादिभिः गतदिवसे दुरापादिते भीषणविस्फोटे 250 जनाः मृताः, शताधिकाश्च क्षताः सञ्जाताः सूच्यन्ते। आप्तराष्ट्रस्थान् प्रत्यावर्तमं पाकिस्तानदेशस्य रहस्यकुतन्त्रकार्याणि अधुना बहिरागतानि। आघाततायिनां पाकिस्तानदेशः परोक्षं सहायनानि प्रदनम् अस्ति। उरीसेना शिबिरम् उपरि कृतमाक्रमणं साक्षीभूतम् अस्ति। भारतीयसेना पाकिस्तानाक्रान्त काश्मीरविभागे रात्रौ प्रविश्य उग्रवादिनां दमनम् अकुर्वन्निति हेतोः पाकिस्तानसेना प्रतिकारः कुर्यादिति सीमाप्रदेशे उद्वेगमयी परिस्थितिः अस्ति। सीमायां वसन्तो नागरिका गृहिणी परित्यज्य क्षेमस्थलानि गन्तुम् आरभन्त। सकल सिद्धतां भारतसेना सन्नद्धा तिष्ठति। भारतदेशस्य वातावरणं मलिनं। वातावरणमालिन्यविषये विश्वस्मिन् भारतं द्वितीयस्थानं लभते। प्रथमस्थाने लभते चीनादेशः। भारतदेशे प्रतिवर्षे 6 लक्षाधिकजनाः वातावरणमालिन्यकारणेन हिमालयं प्रविशन्ति। जनाः भूमौ स्थितेषु देशेषु वस्तुम् अयोग्यो देशोऽयं स्वास्थ्यसंस्था वर्ल्ड हेल्थ ऑर्गनाइजेशन न्यवेदयत्। चीन देशः प्रतिवर्ष 10 लक्षाधिक प्रजाः वातावरणं मालिन्यं कारणेन मृत्युकवली भवन्ति इति च तया संस्थाया निगदितम्। व्यापारक्षेत्रे टाटा इति उद्योगसंस्थायाः निदेशकमण्डलः अध्यक्षं सायरस् मिस्त्रीं निराकृतवान्। एते आकस्मिकनिर्णये भारते विदेशेषु च व्यापारिणः प्रवृत्ताः जाताः। सायरस् मिस्त्री भारतस्य प्रतिष्ठित उद्योगसम्पन्नं टाटा इत्यस्य 6ठः अध्यक्षः आसीत्। टाटा सन्स् निदेशकमण्डलेन रतन टाटा अन्तःकालीन अध्यक्षः नियुक्तः। उत्तरप्रदेशस्य कांग्रेस् पक्षस्य प्रदेश समितेरध्यक्षिणी गुरुवासरे अखिल भारत कांग्रेस् पक्षाय त्यागपत्रं दत्त्वा नवदेहल्यां भारतीय जनता पक्षस्य कार्यालये भाजपा राष्ट्र उपाध्यक्षस्य अमित शाह सम्मुखे भारतीय जनता पक्षं प्रविवेश। प्रधानमन्त्रिणा नरेन्द्र मोदिना सदृशः अन्यः नेता नास्ति। भारतीय जनता पक्षेण समानः अन्यः पक्षे न वर्तते।
काश्मीरप्रदेशे भारतीययोद्धाः झटिति शत्रूनाक्रमणतान् ननशुः यत् कार्यमाविश्वं सर्वे प्रशंसुः। परं काङ्ग्रेस् पक्षस्य प्रमुखाः नेतरः सम्यक् प्रतिक्रियावाचनानि नैवोचुः। राहुल गांधी प्रधानिनं नरेंद्र मोदिनं खून की दलाल इति पदेन निन्दितवान्। एतन् समीचीनमिति राहुल गांधिनं चिक्षेप। 25 वर्षाणां राजकीयजीवनेषु 25 वर्षाणां यावत् कांग्रेस् पक्षे सेवामहं कृतवती। स उवाच, अस्याः त्यागपत्रेण कांग्रेस् पक्षमुपरि हानिकारकप्रभावो नैव इति कांग्रेस् नेता राजबब्बर उवाच। क्रीडाक्षेत्रे राजकोटे भारत-इंग्लैण्डयोर्मध्ये अनुवर्तमानः प्रथमः क्रिकेट् निकषद्वन्द्वः इदानीम् अनिर्णयात्मकम् अवसानं प्रति अग्रेसरन् अवलोक्यते। सायना नेहवाल आगामी मासे चाइना ओपन इत्यस्मिन् बैडमिण्टन् द्वन्द्वे परितिष्ठस्यते। सा गतवर्षे अस्मिन् क्रीडायां रनर्स् अप् आसीत्, अपि च 2014 वर्षे सा अस्मिन् चाइना ओपन द्वन्द्वे विजयी भूतवती। सा जानुपीडाकारणात् रियो ओलम्पिक्स् क्रीडायां पराजिता। पुनः स्वस्थाभूत्वा सा आगामी मासे क्रीडिष्यति। रामायण वाचन व्याख्यान कार्यक्रमः। परम्पराख्यायाः संस्थायाः आश्रये अत्र वसुदेवाचार्य भवने श्रीमद् वाल्मीकि रामायण वाचन व्याख्यानयोः कार्यक्रमः सम्पद्यते। अक्टोबर् मासे अरण्यकाण्डस्य वाचनं व्याख्यानं च सम्पन्नम्। प्रतिदिनम् एको विद्वान् विदुषिवा रामायणस्य श्लोकान् वाचयति स्म। अपारो विद्वान् विदुषीव व्याख्यानं खण्डभाषायां करोति स्म। श्रोतारः महत्या आसक्त्या शृण्वन्ति स्म। वाल्मीकेः शब्दानां सौष्ठवं भावानां हृद्यङ्गमतां चानुभूय सर्वे हर्षयन्ति स्म। नवम्बर् मासे एव किष्किन्धकाण्डस्य वचनं व्याख्यानं च भविष्यतः। भारतवर्षस्य अन्येषु नगरेषु च संस्कृतिप्रेमवद्भिः एतादृशाः कार्यक्रमाः आयोजनीयाः। एवं खलु अस्माकं देशस्य जीवनमौल्यानाम् उद्बोधनं भविष्यति। संस्कृतभाषां जनप्रियां कर्तुम् एष राजमार्गः। वाल्मीकिरेव भारतवर्षस्य आदिकविः। तस्य काव्येयो मधुरिमा, या सरलता, यत् ज्ञानं तत् अस्मिन् कार्यक्रमे सर्वेषां वशं वदं जातम्। एवं सर्वत्र देशे भवद्विधि अस्माकम् आशा। आदौ जनानां मानस्सु संस्कृत प्रीतिरुत्पादनीया, ततो ज्ञानं प्राप्तं ते स्वयं प्रयतिष्यन्ते। एवं संस्कृतं च संस्कृतिश्च वर्धिष्येते।